नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे अद्य पञ्चाधिकद्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे णम प्रहुवत्वे शब्दे च इति धातोः रूपाणि निगदितानि। ततः अग्रे अद्य गम लृ सिप सृप लृ गतौ इत्यारभ्य धातूनां रूपाणि निगदितुं प्रयत्यते। गतौ अर्थे द्वौ धातुस्तः गमलृ स्लिप्लृ उभयोरपि लृकारः इत्संज्ञको वर्तते। इदित्वात् लृकारस्य लोपो भवति, तर्हि धातुः भवति गम सृप। द्वावपि अनुदात्तौस्तः अर्थात अनिट्कौस्तः। मकारान्तेषु गम नम यमो रमिः तत्र गम धातुः वर्तते। पकारान्तेषु सृप धातुः अपि पठितः अस्ति, स्मर्यते कारिका। मन्यहन्नाप क्षिप छुपी तप तिपः तृप्यति दृप्यति लिप लुप वप शप स्वप सृपी अंतिमः अयम् अस्ति। पान्तेषु त्रयोदशसु अनिट्केषु अंतिमः धातुः वर्तते सृप। मान्तेषु चतुर्षु अनिट्केषु प्रथमः धातुः वर्तते गम। गम नम यमो रमिः भवतु। तर्हि रूपाणि वक्तव्यानि। गम धातोः लटि लकारे कानि रूपाणि भवन्ति? तत्र रूपाणि साधनीयानि। गम धातोः लटि लटः स्थाने प्रथम पुरुषैकवचने तिवादेशे कर्तरि शप इति शपि अनुबंध लोपे गम अति। अस्याम् अवस्थायां गमः मकारस्य छकारादेश विधानार्थं सूत्रमस्ति। किमस्ति सूत्रम्? इषु गमि यमां छः। सूत्रे द्वे पदे स्तः इषु गमि यमाम् इति षष्ठी बहुवचनान्तं, छः इति प्रथमैकवचनान्तम्। इषु गमि यमाम् इत्यत्र त्रयाणां धातूनां द्वन्द्वो वर्तते। इषुश्च गमिश्च यम च इति इषु गमि यमः तेषाम्। अर्थः कः अस्ति? अर्थः क्रियते येषां छः स्यात् शीति परे। शीति इति पदस्य अनुवृत्तिरस्ति। कुतः? कस्मात् सूत्रात् शीति पदस्य अनुवृत्तिरस्ति? ष्ठिबु क्लमु चमां शीति। ततः शीति इति अनुवृत्तम्। अतः इष धातोः गम धातोः यम धातोश्च छकारादेशो भवति। अलोन्त्यस्य इति अन्त्यस्य भवति। इषः शकारस्य, गमः मकारस्य, यमश्च मकारस्य स्थाने छकारः आदेशो भवति। कुत्र भवति? शीति प्रत्यये परतः। शीत् प्रत्ययः यथा शप वर्तते तस्मिन् शपि परे एतेषां त्रयाणां धातूनां छकारः अन्तादेशो भवति। गम धातुस्तु एक एव वर्तते, यम धातुः अपि एक एव। परम् ईश धातुः एकः एव नास्ति। ईश धातवः त्रयः सन्ति। कुत्र सन्ति? ईश गतौ दिवादौ वर्तते। शन विकरणः तस्य रूपं भवति इष्यति। इष आभीक्ष्ण्ये क्रियादिः वर्तते। स्ना विकरणः तस्य रूपं भवति इष्णाति। अनयोः धातोः चकारादेशो नास्ति। षित् प्रत्ययस्तु अस्ति उभयत्र। शन अयमपि षित् वर्तते, स्ना अयमपि षित् वर्तते, परन्तु
तयोः प्रत्यययोः परतः ईश धातोः शकारस्य छकारादेशो नास्ति। तर्हि कस्यास्ति? तुदादौ धातुः वर्तते इषु इच्छायां, तस्य रूपं भवति लटि इच्छति। अनेन सूत्रेण षकारस्य स्थाने छकारादेशे कृते तुगागमे श्चुत्वे इच्छति इति रूपं भवति। दिवादेः कथं न भवति? क्रियादेर्वा कथं न भवति? तुदादेरेव कस्मात् कारणात् भवति? त्रयाणामपि इष धातूनां षकारस्य स्थाने छकारादेशः स्यात् इति प्रश्नः आगच्छति मनसि। यदि आगच्छति तर्हि प्रश्नस्य उत्तरं किम्? किम् उत्तरं? सूत्रं किमस्ति? ईषु गमीयमां छः। ईषु इति उदितः उच्चारणं वर्तते। यह ईश धातुः उदित वर्तते, तस्य भवति छकारादेशः। कः वर्तते उदित? तुदादौ ईषु इच्छायाम् अयम् उदित वर्तते, तस्यैव अत्र ग्रहणम् अस्ति। दैवादिकः उदित नास्ति, तत्र ईशगतौ वर्तते। क्रियादौ अपि उदित नास्ति, तत्रापि ईश आवीक्ष्णीये वर्तते। अतः उदित्वा भावात् तयोर्ग्रहणम् अत्र सूत्रे नास्ति। भवतु। तो सूत्रस्य अर्थो जातः ईषु गम्यमां धातूनां छकारादेशो भवति शिति प्रत्यये परतः। तत्र गम अति इत्यत्र शित् प्रत्ययः वर्तते शप्, तस्मिन् परे गम धातुः अस्ति, तस्य छकारादेशो भवति, मकारस्य स्थाने छकारः। तर्हि किं रूपं जातं? गच्छ। गच्छ छे च इति तुगागमः भवति। छे परे ह्रस्वस्य ग इत्यत्र अकारस्य तुक् भवति। कित्वात् अन्तावयवो भवति। अनुबन्धलोपे तकारः अवशिष्यते, तस्य तकारस्य छकारे परे श्चुत्वं भवति। श्चुत्वेन तकारस्य स्थाने चकारो भवति। तेन रूपं जायते गच्छति। एवं च लटि रूपाणि भवन्ति गच्छति गच्छतः गच्छन्ति, गच्छसि गच्छथः गच्छथ, गच्छामि गच्छावः गच्छामः। एवमेव सर्वत्र शप विषये सार्वधातुकेषु लकारेषु लोटि गच्छतु गच्छतात् गच्छतां गच्छन्तु, गच्छ गच्छतात् गच्छतं गच्छत, गच्छानि गच्छाव गच्छाम। लङि अगच्छत् अगच्छताम् अगच्छन्, अगच्छः अगच्छतम् अगच्छत, अगच्छम् अगच्छाव अगच्छाम। विधिलिङि गच्छेत् गच्छेतां गच्छेयुः, गच्छेः गच्छेतं गच्छेत, गच्छेयं गच्छेव गच्छेम। यत्र यत्र शप विकरणः भवति तत्र तत्र मकारस्य छकारो भवति। तेषां चतुर्णां सार्वधातुक लकाराणां रूपाणि उक्तानि। अन्येषु षट्सु आर्धातुकलकारेषु षित् प्रत्ययः नास्ति, अतः तत्र छकारादेशो न भवति। लिटि गम धातुर् लिटि लिटः स्थाने प्रथम पुरुषैकवचने तिपि, दीपः स्थाने अणालादेशे अनुबन्धलोपे धातोर्द्वित्वे पूर्वस्य अभ्यास संज्ञायां तत्र हलादिशेषे मकारलोपे ग गम अ अभ्यासे गकारस्य कुहोश्चुः इति चुत्वेन जकारे, जकारस्य अभ्यासे चर्च इति जस्त्वेन पुनः जकारे य गम अ। नलहणित्वात् गम इत्यस्य उपधायाः अकारस्य अत उपधाया इति वृद्धिः। वृद्धौ अकारस्य आकारादेशो भवति, तेन रूपं भवति जगाम। द्विवचने जगम अतुष, बहुवचने जगम उस। अस्याम् अवस्थायाम् उपधायाः अकारस्य लोपार्थं सूत्रं प्रवर्तते। किमस्ति सूत्रं? वदन्तु।
गम धातोरेव प्रारभ्यते सूत्रम गम हन जन खन घसाम लोप किंगित्यनङि सूत्रमस्ति गम हन जन खन घसाम लोप किंगित्यनङि अंग भिन्ने इति ङिति प्रत्यये परतः गमादीनां गम हन जन खन घसाम उपधायाः लोपो भवति। अत्र अतुषादयः प्रत्ययाः कितः सन्ति असंयोगाल् कित् इत्यनेन कित्सु प्रत्ययेषु द्विवचन बहुवचनेषु किं भवति गमः उपधायाः अकारस्य लोपो भवति। अकार लोपे कृते जग्म अतुस् सम्मेलने जग्मतुः एवं बहुवचने जग्मुः। मध्यम पुरुषैक वचने एक वचनम सिप अयं पित् अस्ति पित्वात् अस्य कित् संज्ञा नास्ति अपितः कित् संज्ञा भवति। धातुः अनिट् वर्तते अतः आर्धातुकस्येट् बलादेः इत्यनेन प्राप्तस्य थलः इडागमस्य निषेधो भवति एकाच उपदेशे नुदात्तात्। ततः क्रादिनियमेन इडागमः प्राप्तो भवति लिटि लकारे तस्य उपदेशे त्वतः इत्यनेन निषेधो भवति। अकारवान् धातुः वर्तते गम धातुः तम निषेधम अपि बाधित्वा भारद्वाज नियमः प्रवर्तते तेन विकल्पेन थलः इडागमो भवति। इडागम पक्षे रूपं भवति जगम इथ सम्मेलने जगमिथ इडागमा भावे जगम थ इति वर्तते कित्वा भावात् उपधालोपो न भवति। मकारस्य अनुस्वारः अनुस्वारस्य यही परसवर्णः इति परसवर्णः नकारो भवति तर्हि रूपं भवति जगन्थ एवं मध्यम पुरुषैक वचने जगमिथ जगन्थ इति रूपद्वयम्। द्विवचने अकारलोपे जगमथुः बहुवचने अकारलोपे जग्म। उत्तम पुरुषैक वचने णलः विकल्पेन अणित्वात् अणित्व पक्षे वृद्धौ अणित्वा भाव पक्षे वृद्ध्यभावे जगाम जगम इति रूपद्वयम्। द्विवचन बहुवचनयोः क्रादिनियमेन वमयोः इडागमे उपधायाः अकारस्य लोपे जग्मिव जग्मिम इति रूपाणि भवन्ति। अवगतम्? तेन लिटि रूपाणि सन्ति जगाम जग्मतुः जग्मुः जगमिथ जगन्थ जग्मथुः जग्म जगाम जगम जग्मिव जग्मिव। लुटि धातुः अनिट्त्वात् तासः इडागमो न भवति। मकारस्य अनुस्वारः अनुस्वारस्य परसवर्णः नकारो भवति तेन रूपाणि भवन्ति गन्ता गन्तारौ गन्तारः गन्तासि गन्तास्थः गन्तास्थ गन्तास्मि गन्तास्वः गन्तास्मः। लिटि तत्रापि स्य प्रत्ययस्य आर्धातुकस्य बलादेः इत्यनेन प्राप्तस्य इडागमस्य एकाच उपदेशेनुदात्तात् इति निषेधे पुनस्तत्र इडागम विधानार्थं सूत्रम् अस्ति। किमस्ति सूत्रम्? गमेरिट् परस्मैपदेषु गमेः परस्य सकारादेः आर्धधातुकस्य इट् स्यात्। गमेरिट् गमेः इति पंचम्येक वचनं वर्तते। गमेः इट् न भवति गमेः परस्य आर्धातुकस्य इट् भवति। इडागमस्तु आर्धातुकस्य भवति धातोस्तु न भवति। गमेः इति पंचम्येक वचनम् इट् इति प्रथमैक वचनं परस्मैपदेषु इति सप्तमी बहुवचनान्तम्। सूत्रस्य अर्थः कः अस्ति? गमेः परस्य गमेः इत्यस्य पंचमी विभक्तेः कारणात् अर्थो जायते गमेः परस्य तस्माद् इत्युत्तरस्य इति परिभाषया। सकारादेः आर्धधातुकस्य
सकारादेः आर्धातुकस्य अयम् अर्थः कथं जातः? आर्धातुकस्य इति पदस्य अनुवृत्तिरस्ति आर्धातुकस्य बलादेः सूत्रात्। से इति पदस्यापि अनुवृत्तिरस्ति। कस्मात्? से सिचि कृत छ्रित त्रिद नृतः इति सूत्रात् से इति सप्तम्यन्तस्य पदस्य अनुवृत्तिरस्ति। से इति सप्तमीरस्ति, सकारः वर्णवाचकः वर्तते, अतः सप्तम्यन्त अल्वाचक शब्दग्रहणात् तदादि विधिर्भवति। तदंत विधिं बाधित्वा यस्मिन् विधिस्तदादा वल्ग्रहणे तेन से इत्यस्य अर्थः भवति सकारादेः। से इत्यत्रया सप्तमी, सा सप्तमी आर्धातुकस्य इति षष्ठ्यनुरोधात् षष्ठ्यन्ततया विपरिणम्यते। अतः से अर्थात् सकारादेः आर्धातुकस्य किं भवति? इट भवति, इडागमो भवति। गम धातोः परस्य सकारादेः आर्धातुकस्य इडागमो भवति। कः अस्ति सकारादिः आर्धातुकसंज्ञकः? स्यः लृटि लकारे लृङि लकारे च तस्य स्यस्य इडागमो भवति। स्यस्य इडागमे कृते टित्वात् तदादौ स्य इत्यस्य आदौ स्थितिर्भवति। तर्हि गम इ स्य ति सकारस्य प्रत्ययावयवस्य षत्वं भवति। आदेश प्रत्यययोः रूपाणि भवन्ति गमिष्यति, गमिष्यतः, गमिष्यन्ति, गमिष्यसि, गमिष्यथः, गमिष्यथ, गमिष्यामि, गमिष्यावः, गमिष्यामः। रात्रिर्गमिष्यति भविष्यति सुप्रभातम्, भास्वानुदेष्यति हसिष्यति पंकजश्रीः, इत्थं विचिन्तयति कोशगते द्विरेफे, हा हन्त हन्त नलिनीं गज उज्जार। गमिष्यति इति पदस्य प्रयोगः वर्तते। लोटि लङि विधिलिङि एतेषु लकारेषु रूपाणि पूर्वमेव उक्तानि। अग्रे आशीर्लिङि रूपाणि भवन्ति गम्यात्, गम्यास्तां, गम्यासु, गम्याः, गम्यास्तं, गम्यास्त, गम्यासं, गम्यास्व, गम्यास्म। लुङि धातुः लृदित् वर्तते। लृदित्वस्य फलं किम्? पुषादि द्युताद्य लृदितः परस्मैपदेषु इति सूत्रेण लृदितः धातोः परस्य चलेः स्थाने सिजादेशं बाधित्वा अङादेशो भवति। तद्धातोः लृदित्वात् चलेः स्थाने अङ् भवति। तर्हि अङि प्रत्यये परे उपधायाः लोपस्तु न भवति। तत्र सूत्रे अनङि इति पर्युदाशात्। गम हन जन खन घसाम लोपः किङित्यनङि। ङित्तु वर्तते परन्तु अङि प्रत्यये परे न भवति उपधा लोपः। तेन लुङि रूपाणि भवन्ति अगमत्, अगमताम्, अगमन्, अगमः, अगमतम्, अगमत, अगमम्, अगमाव, अगमाम। लृङि यथा लृटि लकारे स्यस्य इडागमः तथा स्यस्य इडागमो भवति। अतः रूपाणि भवन्ति अगमिष्यत्, अगमिष्यताम्, अगमिष्यन्, अगमिष्यः, अगमिष्यतम्, अगमिष्यत, अगमिष्यम्, अगमिष्याव, अगमिष्याम। गतौ अर्थे यद्यपि बहवः धातवः सन्ति परन्तु तेषु सर्वेषु बाहुल्येन प्रयोगः अस्यैव गम धातोः भवति गतौ अर्थे। अन्येषां तथा प्रयोगो नास्ति। गमः अनन्तरं या धातोः इण धातोश्च प्रयोगो भवति। परन्तु बहुलाः प्रयोगाः अस्यैव सन्ति।
गच्छ गच्छ, गणाध्यक्ष, गच्छ त्रैलोक्य रक्षक, विसर्जन काले उच्यते भक्तानाम अभयंकर्ता त्राता भव भवार्णवात्। गच्छ गच्छ इत्युच्यते। जगाम सद्यस्तपसे, स्मर्यते कुत्र वर्तते, दुर्गा सप्तशत्यां जगाम, लिटि लकारे प्रयोग। दर्शनार्थम अम्बाया नदी पुलिन संस्थितः। भवतु गम धातोः रूपाणि सर्वाणि उक्तानि। अत्र ग्रन्थे कानिचन रूपाणि लिखितानि आचार्येण। गच्छति इति लटि, जगाम जगमतु जगमुः लिटि प्रथम पुरुषे त्रिषु वचनेषु, जगमिथ जगन्थ मध्यम पुरुषे एक वचने, गन्ता लुटि लकारे, गमेरिट इति सूत्रानन्तरं गमिष्यति लृटि, लृदित्वात् अंग अनंग इति पर्युदाशात् नोपधा लोपः अगमत्। अगमत् इति लुङि लकारे रूपम् उक्तं, तत्र लृदित्वात् कारणात् चले स्थाने अंगादेशो जातः। अंगहंगित्वेपि सूत्रे अनंग इति पर्युदाशात् कारणात् उपधायाः अकारस्य लोपो न भवति। एवं अस्य रूपाणि सम्पूर्णानि। अग्रे सृप धातुः वर्तते, तस्य लटि कार्यं किंचित विशिष्टम् अत्र नास्ति। लटि तिपि शपि उपधा गुणे सृप इत्यस्य उपधायां ऋकारस्य गुणो भवति। उरण्डप्रः इति रप्रत्वे अरादेशो भवति। रूपाणि भवन्ति सर्पति सर्पतः सर्पन्ति, सर्पसि सर्पथः सर्पथः, सर्पामि सर्पावः सर्पामः। सर्प शब्द अस्मादेव धातुः सिद्ध्यति। सर्प सर्पति इति सर्प। अग्रे लिटि लकारे सृप धातुः लिटि, लिटि लकारे तदेव उक्तं। लिटि नहीं लिटि इति, लिटि लकारे इत्युक्तं। लिटि लकारे प्रथम पुरुषैक वचने तिपि, तिपः स्थाने अडलि, धातोर्द्वित्वे सृप सृप अ, पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे उरत इति ऋकारस्य अत्वे रप्रत्वे सर्प सृप अ, अभ्यासे हलादिशेषे स सृप अ, नलि परे सृपः उपधायाः ऋकारस्य गुणो भवति, रप्रत्वं भवति, रूपं भवति ससर्प। अतुषादिषु कित्वात् गुणो न प्रवर्तते, तत्र ससृप अतुस् सम्मेलने ससृपतुस्, ऋत्वे विसर्गे ससृपतुः, बहुवचने ससृपुः। अयं धातुरपि अनुदात्तः वर्तते, अर्थात् अनिट् वर्तते। पूर्वमेव उक्तं सृप धातुः अनिट् अस्ति। अनिट्त्वात् थलः लिटि लकारे क्रादिनियमेन इडागमो भवति। अयम् अजन्तो नास्ति, अकारवान् वा नास्ति, अतः अत्र भारद्वाज नियमस्य प्रवृत्ति कथा नास्ति। क्रादिनियमेनैव थलः वस्य च मस्य च इडागमो भवति। तर्हि लिटि रूपाणि भवन्ति ससर्पिथ, ससृपथुः, ससृप, ससर्प, ससृपिव, ससृपिम। अग्रे लुटि लकारे तासी प्रत्यये परतः सृप धातोः उपधायाः ऋकारस्य गुणः प्राप्तः। तं गुणं बाधित्वा अमागमार्थं सूत्रम् अस्ति। तत्सूत्रं किमस्ति? अनुदात्तस्य चर्दुपधस्यान्यतरस्याम्। अत्र सूत्रे कियन्ति पदानि सन्ति वदन्तु। अनुदात्तस्य इति एकं षष्ठ्येकवचनान्तं, ततः अग्रे च इति अव्ययम्, ततः अग्रे ऋदुपधस्य इति षष्ठ्येकवचनान्तं,
अग्रे अन्यतरस्याम् इति। अनुवृत्तिः कास्ति? एका च उपदेशे नुदात्तात् इति सूत्रात् उपदेशे इति पदस्य अनुवृत्तिः अस्ति। किंच सृजिदृशोर्झल्यमकिति इति सूत्रात् सृजिदृशोः इति पदं विहाय अन्येषां त्रयाणाम् अपि पदानाम् अनुवृत्तिरस्ति। झलि अम् अकिति। तेन सूत्रस्य अर्थो जायते उपदेशे अनुदात्तो य ऋदुपधः धातुः। यह धातुः उपदेशे अनुदात्तो भवति यश्च ऋदुपधः अस्ति, यस्य उपधायां ऋडिकारो वर्तते, यथा श्रिप धातुः ऋदुपधः अस्ति, उपदेशे अनुदात्तः अपि अस्ति। तस्य धातोः अम् वा स्यात्। अम् अयम् आगमः। अम् आगमो भवति विकल्पेन वा अन्यतरस्यां विकल्पेन भवति। कुत्र? तो झलादौ अकिति परे, कित् भिन्ने झलादौ प्रत्यये परे। अत्र प्रत्ययः अस्ति तास्, सः झलादिः अस्ति, किंच अकित् अपि अस्ति। तासः कित् संज्ञा तु नास्ति। तो कित् भिन्नः झलादिः प्रत्ययः अस्ति तास्, तस्मिन् तासि प्रत्यये परे गुणं बाधित्वा अनेन सूत्रेण श्रिप धातोः अमागमो भवति। अम आगमः मित् वर्तते, मित्वात् मिदचोन्त्यात् परः इत्यनेन अचः ऋकारात् परः भवति अमागमः। अमि मकारः अवशिष्यते, तर्हि किं रूपं जातं? श्री अप यणि स्रप। स्रप इत्यत्र प्रत्यययोगे रूपाणि भवन्ति। स्रप्ता स्रप्तारौ स्रप्तारः, स्रप्तास्थि स्रप्तास्थ स्रप्ता, स्रप्तासि स्रप्तास्थः स्रप्तास्थः, स्रप्तास्मि स्रप्तास्वः स्रप्तास्मः। विकल्पेन भवति अमागमः। यदा अमागमो न भवति तदा गुणो भवति। गुणे कृते ऋकारस्य अरपरत्वे अरादेशो भवति, तदा रूपाणि भवन्ति। सर्पता सर्पतारौ सर्पतारः, सर्पतासि सर्पतास्थः सर्पतास्थः, सर्पतास्मि सर्पतास्वः सर्पतास्मः। संपूर्णः क्रियताम् अस्य धातोः अन्येषु लकारेषु रूपाणि सम्पाद्यताम्। यथा लुटि लकारे तासि परे विकल्पेन अमागमो भवति, तथैव लृटि लकारे अपि अग्रे लृङि लकारे अपि स्य प्रत्ययः अपि झलादिः वर्तते, अकित् वर्तते, तस्मिन् प्रत्ययेपि अमागमो विकल्पेन भवति। अमागम पक्षे यणि रूपाणि भवन्ति। स्रप्स्यति स्रप्स्यतः स्रप्स्यन्ति, स्रप्स्यसि स्रप्स्यथः स्रप्स्यथः, स्रप्स्यामि स्रप्स्यावः स्रप्स्यामः। एवमेव अत्र द्वितीयमपि रूपम् अमागमाभावे गुणे कृते सर्प्स्यति सर्प्स्यतः सर्प्स्यन्ति, सर्प्स्यसि सर्प्स्यथः सर्प्स्यथः, सर्प्स्यामि सर्प्स्यावः सर्प्स्यामः। लोटी सर्पतु सर्पतात् सर्पतां सर्पन्तु, सर्प सर्पतात् सर्पतं सर्पत, सर्पाणि सर्पाव सर्पाम। लङि असर्पत असर्पताम असर्पन्, असर्पः असर्पतम असर्पत, असर्पम असर्पाव असर्पाम। विधिलिंगी सर्पेत सर्पेताम सर्पेयुः, सर्पेः सर्पेतम सर्पेत, सर्पेयम सर्पेव सर्पेम। आशीर्लिंगी श्रिप्यात् श्रिप्यास्ताम श्रिप्यासुः, श्रिप्याः श्रिप्यास्तम श्रिप्यास्त, श्रिप्यासम श्रिप्यास्व श्रिप्यास्म। लुङि धातोः लृदित्वात् पुषादि द्युताद्य लृदितः परस्मैपदेषु इति च्लेः अङ्गादेशो भवति। अङ्गः ङित्वात् धातोः उपधायाः ऋकारस्य गुणो न भवति, किञ्च इति गुणनिषेधो जायते। तेन रूपाणि भवन्ति अश्रिपत् अश्रिपताम् अश्रिपन्, अश्रिपः अश्रिपतम् अश्रिपत, अश्रिपम् अश्रिपाव अश्रिपाम। लृङि अमागम पक्षे
अस्रप्स्यत अस्रप्स्यताम अस्रप्स्यन् अस्रप्स्यः अस्रप्स्यतम अस्रप्स्यत अस्रप्स्यम अस्रप्स्याव अस्रप्स्याम। अमागमा भाव पक्षे गुणे असर्प्स्यत असर्प्स्यताम असर्प्स्यन् असर्प्स्यः असर्प्स्यतम असर्प्स्यत असर्प्स्यम असर्प्स्याव असर्प्स्याम। एवं अस्यापि धातोः रूपाणि सम्पूर्णतां गतानि। अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।